गांडीवं स्रंसते हस्तात् गांडीवं स्रंसते हस्तात् त्वक्चैव परिदह्यते त्वक्चैव परिदह्यते न च शक्नोम्यवस्थातुम् न च शक्नोम्यवस्थातुम् भ्रमतीव च मे मनः भ्रमतीव च मे मनः गांडीवं स्रंसते हस्तात् त्वक्चैव परिदह्यते न च शक्नोम्यवस्थातुम् भ्रमतीव च मे मनः गांडीवं स्रंसते हस्तात् त्वक्चैव परिदह्यते न च शक्नोम्यवस्थातुम् भ्रमतीव च मे मनः निमित्तानि च पश्यामि निमित्तानि च पश्यामि विपरीतानि केशव विपरीतानि केशव न च श्रेयोनुपश्यामि न च श्रेयोनुपश्यामि हत्वा स्वजनमाहवे हत्वा स्वजनमाहवे निमित्तानि च पश्यामि विपरीतानि केशव न च श्रेयोनुपश्यामि हत्वा स्वजनमाहवे निमित्तानि च पश्यामि विपरीतानि केशव न च श्रेयोनुपश्यामि हत्वा स्वजनमाहवे नकांक्षे विजयं कृष्ण नकांक्षे विजयं कृष्ण न च राज्यं सुखानि च न च राज्यं सुखानि च किन्नो राज्येन गोविन्द किन्नो राज्येन गोविन्द किं भोगैर्जीवितेन वा किं भोगैर्जीवितेन वा न काङ्क्षे विजयं कृष्ण न च राज्यं सुखानि च किन्नो राज्येन गोविन्द किं भोगैर्जीवितेन वा न काङ्क्षे विजयं कृष्ण न च राज्यं सुखानि च किं नो राज्येन गोविन्द किं भोगैर्जीवितेन वा येषामर्थे काङ्क्षितं नः येषामर्थे काङ्क्षितं नः राज्यं भोगाः सुखानि च राज्यं भोगाः सुखानि च तैमेव स्थिता युद्धे तैमेव स्थिता युद्धे प्राणांस्त्यक्त्वा धनानि च प्राणांस्त्यक्त्वा धनानि च येषामर्थे काङ्क्षितं नः राज्यं भोगाः सुखानि च
तैमेव स्थिता युद्धे प्राणांस्त्यक्त्वा धनानि च येषामर्थे कांक्षितं नः राज्यं भोगाः सुखानि च तैमेव स्थिता युद्धे प्राणांस्त्यक्त्वा धनानि च।